श्रीमनोहराय शाश्वताय मङ्गलम् गुरुवराय मङ्गलम् दत्तात्रेय मङ्गलम् राम राम मङ्गलम् रामकृष्ण मङ्गलम् अय्यप्प मङ्गलम् मणिकण्ठा मङ्गलम् शबरीश मङ्गलम् शास्त्राय मङ्गलम् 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 नित्यजय मङ्गलम् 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 नित्यशुभ मङ्गलम् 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 नित्यजय मङ्गलम् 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 नित्यशुभ मङ्गलम् चन्द्राय जनकराजना मनोहराय मामकाभीष्टदाय महितमङ्गलम् चारु कुङ्कुमो प्रेत चन्दनालु चर्चिताय हारकटक शोभिताय पूरिमङ्गलम् विमरूपाय विविध वेदान्त वेदाय सुमन चित्तकारिताय शुभमङ्गलम् रामचान्द्र जानकी स्वामी भद्रगिरिवराय